नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। आरंभे मम परिचय वदामि। मम नाम वेंकटरमणः। मम नाम वेंकटरमणः। भवतः नाम किम्? मम नाम हरिः। भवतः नाम किम्? मम नाम सुशीलेन्द्रः। भवतः नाम किम्? मम नाम हरिः। भवान् वदतु। मम नाम विश्वासः। भवत्याः नाम किम्? मम नाम मिथिला। मम नाम वेदा। मम नाम दीपिका। अहम् शिक्षकः। भवान् कः? अहम् छात्रः। भवान् कः? अहम् बालकः। भवती का? अहम् छात्रा। भवती का? अहम् गृहिणी। समीचीनम्। भवान् उत्तिष्ठतु। भवान् उत्तिष्ठति। भवन्तः उत्तिष्ठन्ति। भवान् उपविशतु। भवान् उपविशति। भवन्तः उपविशन्ति। भवन्तः उपविशन्ति। भवती उत्तिष्ठतु। भवती उत्तिष्ठति। भवत्यः उत्तिष्ठन्ति। समीचीनम्। भवती उपविशतु। भवती उपविशति। भवत्यः उपविशन्ति। उत्तिष्ठति एकवचनम्। उत्तिष्ठन्ति बहुवचनम्। अहम् एकवचनं वदामि, भवन्तः बहुवचनं वदन्तु। अभ्यासं कुर्मः। अस्तु। उत्तिष्ठति। उत्तिष्ठन्ति। उपविशति। उपविशन्ति। हसति। हसन्ति। पठति। पठन्ति। लिखति। लिखन्ति। उपविशतु। उपविशन्तु। प्रार्थना। अहम् एकं वाक्यं वदामि, भवन्तः बहुवचनं वदन्तु। अभ्यासं कुर्मः। पुनरेकम् अभ्यासं कुर्मः। वदतु। वदन्तु। नयतु। नयन्तु। नृत्यतु। नृत्यन्तु। अहम् उपविशामि। अहम् उत्तिष्ठामि। वयम् उत्तिष्ठामः। वयम् उत्तिष्ठामः। भवन्तः उपविशन्तु। वयम् उपविशामः। अभ्यासं कुर्मः। अहम् गच्छामि। वयम् गच्छामः। अहम् पठामि। वयम् पठामः। अहम् लिखामि। वयम् लिखामः। अहम् हसामि। वयम् हसामः। भवान् गच्छति। भवन्तः गच्छन्ति। भवती गच्छति। भवत्यः गच्छन्ति। इदानीम् अहं दर्शयामि, भवन्तः वदन्तु। भवान् गच्छति। भवन्तः गच्छन्ति। भवती गच्छति। भवत्यः गच्छन्ति। सः गच्छति। ते गच्छन्ति। एषः गच्छति। एते गच्छन्ति। का गच्छति। ते गच्छन्ति। सा गच्छति। समीचीनम्। उत्तमम्। तिष्ठतु। अहम् गच्छामि। वयं गच्छामः। अहं गच्छामि। वयं गच्छामः। इदानीं पुनः एकम् अभ्यासं कुर्मः। भवान् गच्छतु। भवन्तः गच्छन्तु। भवान् गच्छतु। भवन्तः गच्छन्तु। भवती गच्छतु। भवत्याः गच्छन्तु। सः गच्छतु। ते गच्छन्तु। एषः गच्छतु। एते गच्छन्तु। का गच्छतु। के गच्छन्तु।
समीचीनम् उत्तमम्। पुस्तकम् अस्ति, पुस्तकम् अस्ति, पुस्तकानि सन्ति, एकं द्वे त्रीणि चत्वारि, चत्वारि पुस्तकानि सन्ति। अत्र कति पुस्तकानि सन्ति? चत्वारि पुस्तकानि सन्ति। समीचीनम्। हरीश गणयतु। एकं द्वे त्रीणि चत्वारि पञ्च। कति अङ्कन्यः सन्ति? पञ्च अङ्कन्यः सन्ति। पञ्च अङ्कन्यः सन्ति, समीचीनम्। भवती वदतु। एकं द्वे त्रीणि चत्वारि पञ्च षट्। कति पर्णानि सन्ति? षट् पर्णानि सन्ति। उत्तमम्। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट। कति चमसाः सन्ति? अष्ट चमसाः सन्ति। समीचीनम्। अत्र कति बालकाः सन्ति? प्रकाशः गणयतु। एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव, नव छात्राः सन्ति। पाण्डवाः कति जनाः? कौरवाः कति जनाः? वर्षे कति मासाः सन्ति? उत्तमम्। मासे कति दिनानि सन्ति? पक्षे कति दिनानि सन्ति? अहम् उत्तरं वदामि, भवन्तः प्रश्नं पृच्छन्तु। उदाहरणं वदामि, अत्र त्रिंशत् जनाः सन्ति, अत्र कति जनाः सन्ति इति भवन्तः पृच्छन्तु। अत्र त्रिंशत् जनाः सन्ति। त्रिंशत् चित्राणि सन्ति। त्रिंशत् दन्ताः सन्ति। समीचीनम्। एषः दण्डः, एषः हस्तः, दण्डः हस्तः, दण्डः हस्ते अस्ति, दण्डः हस्ते अस्ति, दण्डः कुत्र अस्ति? समीचीनम्। एषः आसन्दः, एषः कः? आसन्दः। दण्डः कुत्र अस्ति? उत्तमम्। एषः स्यूतः, एषः स्यूतः, एषः कूपी, कूपी कुत्र अस्ति? उत्तमम्। समीचीनम्। एतत् किम्? धनम्। एषः कोशः, एषः कोशः, धनं कुत्र अस्ति? समीचीनम्। वार्ता पत्रिकायाम् अस्ति, वार्ता पत्रिकायाम् अस्ति, वार्ता कुत्र अस्ति? समीचीनम्। स्थालिका, फलं कुत्र अस्ति? जलं कूप्याम् अस्ति, जलं कूप्याम् अस्ति, जलं कुत्र अस्ति? उत्तमम्। अङ्गुलीयकम्, अङ्गुलीयकम्, अङ्गुलीयकम् अङ्गुल्याम् अस्ति, अङ्गुल्याम् अस्ति, अङ्गुलीयकं कुत्र अस्ति? एकम् अभ्यासं कुर्मः, अहं पत्रं दर्शयामि। वृक्षः वृक्षे, वृक्षः वृक्षे, इदानीं वदन्तु। आपणे, आपणः आपणे, वित्तकोषे, पुनः वदन्तु। वित्तकोषे, विद्यालये,
पुस्तके हिमालयः हिमालये विद्यालयः विद्यालये मार्गः मार्गे आसन्दः आसन्दे नगरे मन्दिरे स्थालिकायां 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 संचिकायां पेटिकायां कूप्या पुनः वदन्तु कूप्या घट्या अंकन्या लेखनी लेखन्या समीचीनम् उत्तमम् इदानीं पुनः एकम् अभ्यासं कुर्मः स्यूतः पुस्तकम् अस्ति पश्यन्तु वाक्यं वदामि स्यूते पुस्तकम् अस्ति वदन्तु स्यूते पुस्तकम् अस्ति ग्रामे गृहम् अस्ति वाटिकायां फलम् अस्ति शालायां शिक्षकः अस्ति लेखन्यां मदी अस्ति नद्यां मीनः अस्ति समीचीनम् इदानीम् अहं शब्दद्वयं वदामि भवन्तः मिलित्वा वदन्तु योजयित्वा वदन्तु लखनौ उत्तरप्रदेशः वदन्तु लखनौ उत्तरप्रदेशे अस्ति पुनः वदन्तु लखनौ उत्तरप्रदेशे अस्ति भोपाल मध्यप्रदेशः भोपाल मध्यप्रदेशे अस्ति मुंबई महाराष्ट्रम् मुंबई महाराष्ट्रे अस्ति मैसूरु कर्नाटके अस्ति बहु समीचीनं बहु उत्तमं इदानीं भवन्तः एकैकं वाक्यं कथयन्ति वा अस्तु समीचीनं कः वदति आरम्भे ओहो भवान् वदतु लेखने आपणे अस्ति उत्तमम् शिक्षकः विद्यालये अस्ति समीचीनम् भोपालः ग्रामे अस्ति फलं वृक्षे अस्ति उत्तमम् गृहिणी गृहे अस्ति समीचीनम् देवालयः ग्रामे अस्ति भवतु वदतु दन्ताः मुखे सन्ति एकम् अभ्यासं कुर्मः मम गृहं भारतदेशे अस्ति इति वदामि भवन्तः भारतदेशे कुत्र अस्ति इति पृच्छन्तु पृच्छतु भवतः कुत्र अस्ति मम गृहं भारतदेशे अस्ति भारतदेशे कर्णाटकप्रदेशे अस्ति कर्णाटकप्रदेशे बेङ्गलूरुनगरे अस्ति बेङ्गलूरुनगरे विद्यारण्यपुरे अस्ति विद्यारण्यपुरे पञ्चममुख्यमार्गे अस्ति पञ्चममुख्यमार्गे दशम उपमार्गे अस्ति दशम उपमार्गे तृतीयभवने अस्ति तत्रैव अस्ति भगिनी सारनाथः कुत्र अस्ति सारनाथः बिहारे अस्ति बिहारे अस्ति सत्यं वा पश्यामि न उत्तरप्रदेशे अस्ति अहो उत्तरप्रदेशे अस्ति अहं पञ्चवादने उत्तिष्ठामि भवान् कदा उत्तिष्ठति अहं पञ्चवादने उत्तिष्ठामि भवान् कदा दन्तधावनं करोति अहं सार्धसप्तवादने दन्तधावनं करोमि वदतु अहं
सार्धसप्तवादने दन्तधावनं करोमि। भवान् कदा योगासनं करोति? अहम् अष्टवादने योगासनं करोमि। भवान् कदा विद्यालयं गच्छति? अहम् अष्टवादने विद्यालयं गच्छामि। भवती कदा विद्यालयं गच्छति? अहं नववादने विद्यालयं गच्छामि। समीचीनं। भवती कदा पूजां करोति? अहं सप्तवादने पूजां करोमि। इदानीं कदा इति शब्दम् उपयुज्य प्रश्नं पृच्छन्तु, अहम् उत्तरं वदामि। प्रकाशः पृच्छतु। भवान् कदा पूजां करोति? अहं पञ्चवादने पूजां करोमि। पृच्छतु। अहं न क्रीडामि। भवान् कदा उत्तिष्ठति? अहं चतुर्वादने उत्तिष्ठामि। भवान् कदा उपहारं स्वीकरोति? अहं सप्तवादने उपहारं स्वीकरोमि। भवान् कदा महाविद्यालयं गच्छति? अहं अष्टवादने विद्यालयं गच्छामि।